नमस्सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अद्य 7मः पाठः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आदौ रघुवंशस्य 12 सर्गस्य 11 श्लोकात् आरभ्य अग्रे विद्यमानान् 10 श्लोकान् पठामः। विप्रोषितकुमारं तद् राज्यमस्तमितेश्वरम् रन्ध्रान्वेषणदक्षाणां द्विषामामिषतां ययौ अथानाथाः प्रकृतयो मातृबन्धुनिवासिनं मौलैरानाययामासुर्भरतं स्तम्भिताश्रुभिः श्रुत्वा तथाविधं मृत्युं कैकेयी तनयः पितुः मातुर्न केवलं स्वस्याः श्रियोऽप्यासीत् पराङ्मुखः ससैन्यश्चान्वगाद्रामं दर्शितानाश्रमालयैः तस्य पश्यन् स सौमित्रे हृदश्रुर्वसति द्रुमान् चित्रकूटवनस्थं च कथितः स्वर्गतिर्गुरोः लक्ष्म्या निमन्त्रयाञ्चक्रे तमनुच्छिष्टसम्पदा। इत्येते श्लोकाः पूर्वस्मिन् वर्गे अस्माभिः अधीताः। स हि प्रथमजे तस्मिन् नकृतः श्रीपरिग्रहे परिवेत्तारमात्मानं मेने स्वीकरणाद् भुवः तमशक्यमपाक्रष्टुं निर्देशात् स्वर्गिणः पितुः ययाचे पादुके पश्चात् कर्तुं राज्याधिदेवते स विसृष्टस्तथेत्युक्त्वा भ्रात्रा नैवाविशत्पुरीम् नन्दिग्रामगतस्तस्य राज्यं न्यासमिवाभुनक् दृढभक्तिरिति ज्येष्ठे राज्यतृष्णापराङ्मुखः मातुः पापस्य भरतः प्रायश्चित्तमिवाकरोत् रामोऽपि सह वैदेह्या वने वन्येन वर्तयन् चचार सानुजः शान्तो वृद्धेक्ष्वाकुव्रतं युवा। प्रारभामहे। रघुवंशस्य 12 सर्गस्य 16 श्लोकः। स हि प्रथमजे तस्मिन् नकृतः श्रीपरिग्रहे परिवेत्तारमात्मानं मेने स्वीकरणाद् भुवः। भरतस्य किञ्चित् चिन्तनम् अत्र कालिदासेन निर्दिष्टमस्ति। रामेण सह मिलित्वा इदानीम् अनुच्छिष्टायाः लक्ष्म्याः ग्रहणं त्वं कुरु इति प्रार्थिते सति अपि रामः तद् नाङ्गीकरोति। रामः अहम् इदानीं न प्रत्यागमिष्यामि इति निर्णयं वदति। एतादृशे निर्णये उक्ते भरतस्य मनसि कः विचारः आगतः तस्य वर्णनम् अत्र कृतमस्ति। सः हि प्रथमजे तस्मिन् अकृतश्रीपरिग्रहे परिवेत्तारम् आत्मानं मेने स्वीकरणाद् भुवः। पश्यामः। सर्वप्रथमं क्रियापदं मेने। कः मेने? सः मेने। प्रथमः शब्दः सः तथा च मेने। सः इत्युक्ते भरतः, मेने इत्युक्ते अमन्यत, चिन्तितवान्, अचिन्तयत् इति अस्ति। कथञ्चिदस्ति, किञ्चिदस्ति इति भरतः अचिन्तयत्। मन इति दिवादिगणस्य धातुः अस्ति, तनादिगणस्य अपि धातुः अस्ति। उभयोः अवबोधने इत्येव अर्थः। दिवादिगणस्य धातोः मन्यते, मन्येते, मन्यन्ते इति रूपाणि, तनादिगणस्य इत्युक्ते अष्टमगणस्य धातोः मनुते, मन्वाते, मन्वते इति रूपाणि। उभयोः अर्थः समानः। तस्य आत्मनेपदे लिट् लकारे प्रथमपुरुषे एकवचनं मेने, स्वीकृतवान्, अचिन्तयत् इति आशयः। भरतः किं मेने? भरतः आत्मानं परिवेत्तारं मेने। अत्र द्वितीयायाः पङ्क्तेः प्रथमः शब्दः परिवेत्तारम् आत्मानं मेने। अत्र कश्चन विशेषः अस्माभिः ज्ञेयः। परिवेत्ता इत्युक्ते किम् इति चेत् यत्र द्वौ बन्धू स्तः तथा च अग्रजस्य विवाहात् पूर्वं
अनुजः विवाहं करोति तत्र सः अनुजः परिवेत्ता अस्ति इति उच्यते। धर्मग्रन्थेषु एतत् निन्द्यकार्यं निषिद्धकार्यम् इति नाम्ना निर्दिष्टम् अस्ति। इत्युक्ते यावत् ज्येष्ठः न विवाहं करोति तावत् अनुजेन कनिष्ठेन विवाहस्य निर्णयः न करणीयः इति आशयः। इदानीं रामः राज्यं न स्वीकरोति। राज्यस्य स्वीकारः इत्युक्ते पृथिव्या सह विवाहः इति अत्र साधर्म्यं कालिदासेन उक्तमस्ति। ज्येष्ठेन अत्र पृथिव्याः स्वीकारः पृथिव्याः ग्रहणं न कृतमस्ति। इदानीं कनिष्ठस्य सकाशे इत्युक्ते भरतस्य सकाशे न कश्चन अन्यः पर्यायः वर्तते। भरतेनैव इदानीं राज्यस्य ग्रहणं करणीयम्। अतः अस्यां स्थितौ सः आत्मानं परिवेत्तारं मन्यते इति आशयः। आत्मानम् इत्युक्ते स्वं, परिवेत्तारम् इत्यत्र परिवेत्तृ इति ऋकारान्त पुल्लिंग शब्दः, तस्य द्वितीया एकवचनं। यथा मया उक्तम्, अग्रजे अविवाहिते सत्यपि यः अनुजः स्वस्य विवाहं करोति सः परिवेत्ता इति नाम्ना ज्ञायते। एतादृशं कार्यं धर्मशास्त्रे निन्द्यं निषिद्धम् इति उक्तमस्ति। राज्यग्रहणम् अपि पृथिव्याः परिग्रहः इत्येव। अतः तदपि अग्रजात् पूर्वम् अनुजेन न कर्तव्यम्। परन्तु इदानीं भरतस्य सकाशे न कश्चन अन्यः पर्यायः। अतः भरतः अहं परिवेत्ता भविष्यामि इति चिन्तयति इति सः मेने इति आशयः। किमर्थम् एतादृशं सः मेने? प्रथमे वाक्ये तस्य कारणं दीयते। प्रथमजे तस्मिन् अकृतश्री परिग्रहे। प्रथमज इत्युक्ते रामः। अस्य शब्दस्य प्रकारद्वयं व्युत्पत्त्याः कृते वक्तुं शक्यते। प्रथमायाः अजायत। प्रथमा इत्युक्ते प्रथमा राज्ञी कौसल्या, तस्याः पुत्रः प्रथमायाः अजायत इति प्रथमजः। नो चेत् प्रथमे काले जातः। चतुर्षु अपि बन्धुषु तत्र सर्वादौ कः जातः इति चेत् रामः जातः। प्रथमे काले जातः, अतः सः प्रथमजः इत्युक्ते ज्येष्ठः। एतादृशः प्रथमजः सम्पत्त्याः लक्ष्म्याः ग्रहणं न करोति। अतः तस्य निर्देशः अकृतश्रीपरिग्रह इति नाम्ना कृतः वर्तते। अकृतः श्रीपरिग्रहः येन सह इति अकृतश्रीपरिग्रहः। अकृतः इत्युक्ते न कृतः, श्रीपरिग्रहः इत्युक्ते श्रियः परिग्रहः, लक्ष्म्याः स्वीकारः। परिग्रहः इत्युक्ते ग्रहणं स्वीकारः। येन राजलक्ष्म्याः ग्रहणं न कृतं, येन राजलक्ष्म्याः स्वीकारः न कृतः, सः अकृतश्रीपरिग्रहः। तादृशः अकृतश्रीपरिग्रहः प्रथमजः इत्युक्ते रामः आसीत्। श्लोके अत्र सती सप्तमी प्रयुक्ता अस्ति। प्रथमजे अकृतश्रीपरिग्रहे सति यदा प्रथमजः अहं लक्ष्मीं न स्वीकरिष्यामि इति निर्णयम् उक्तवान्, तदा किम् अभवत्? भरतस्य सकाशे पर्यायः नासीत्। इदानीं कः तु तत्र राजा भवेदेव। अतः भरतः एव इदानीं क्रमेण, रामः वने अस्ति, लक्ष्मणः वने अस्ति, इदानीं क्रमेण भरतः तत्र राजा इति भवेत्, अन्यः पर्यायः नास्ति। अतः प्रथमजे अकृतश्रीपरिग्रहे सति भुवः स्वीकरणात्। अत्र श्रूयताम्, केवलं रामेण लक्ष्म्याः स्वीकारः न क्रियते चेत् भरतः परिवेत्ता न भवति। रामेण यदा लक्ष्म्याः स्वीकारः न क्रियते, तत्र यदि भरतः तादृशं लक्ष्मीं स्वीकरोति तर्हि सः परिवेत्ता भविष्यति। तदेव अत्र उक्तमस्ति, प्रथमजे अकृतश्रीपरिग्रहे भुवः स्वीकरणात्। भुवः इत्युक्ते पृथिव्याः, स्वीकरणात् इत्युक्ते स्वीकारात्।
पृथिव्याः स्वीकारात् भरतः इदानीं परिवेत्ता इति आत्मानं मन्यते। रामेण राज्यं न स्वीकृतम्, इदानीं मया एव राज्यस्य ग्रहणं करणीयम् इति चिन्तयित्वा भरतः आत्मानं परिवेत्तारम् अमन्यत इति अत्र आशयः। अन्वयं पश्यामः। सः हि तस्मिन् प्रथमजे अकृतश्री परिग्रहे भुवः स्वीकरणात् आत्मानं परिवेत्तारं मेने। यदा रामः अहं न प्रत्यागमिष्यामि इति उक्त्वा राजलक्ष्मीं न स्व्यकरोत्, तदा इदानीं राजलक्ष्म्याः स्वीकारं विना मत्सकाशे अन्यः पर्यायः न वर्तते इति चिन्तयित्वा भरतः स्वं परिवेत्ता इत्युक्ते निन्द्यकार्यस्य कर्ता इति अमन्यत। पुस्तके दत्तः अर्थः: ज्येष्ठे भ्रातरि अकृतविवाहे सति यः परिणयति सः परिवेत्ता इति कथ्यते। यदि रामः राज्यं न स्वीकरोति तर्हि स्वयं राज्यं गृह्णन् परिवेत्ता एव निन्द्येत सद्भिः। सीद रचना सद्भिः इत्युक्ते अन्ये जनाः भरतं निन्दयन्ति, अतः भरतः निन्द्यते कर्मणि प्रयोग। सद्भिः स्वयं राज्यं गृह्णन् परिवेत्ता इव भरतः निन्द्येत इति भरतः अशङ्कत इति अत्र आशयः वर्तते। सद्भिः इत्यत्र प्रातिपदिकं किमस्ति? सत्। सज्जनः सत्। तर्हि सत् सन्तौ सन्तः सत्सन्तौ तदेव। तदेव। रघुवंशस्य 12 सर्गस्य 17 श्लोकः। तमशक्यमपाक्रष्टुं निर्देशात् स्वर्गिणः पितुः ययाचे पादुके पश्चात् कर्तुं राज्याधिदेवते। सरलः श्लोकः। पादुकाद्वयं सः याचति इति आशयः। तम् अशक्यम् अपाक्रष्टुं निर्देशात् स्वर्गिणः पितुः ययाचे पादुके पश्चात् कर्तुं राज्याधिदेवते। किं क्रियापदं? ययाचे। अयाचत। याच इति उभयपदी धातुः अस्ति। अयाचत अयाचत इति उभयथा वक्तुं शक्यते। अपृच्छत्। याच इति धातोः अत्र आत्मनेपदस्य लिट् लकारस्य प्रथमपुरुष एकवचनम् अस्ति। कः अयाचत्? भरतः। अत्र श्लोके न वर्तते, परन्तु पूर्वस्मात् श्लोकात् तत्र सन्दर्भः स्वीक्रियते। सः भरतः ययाचे। कं ययाचे? श्लोकस्य प्रथमः शब्दः तं ययाचे। पुनरेकवारं रामम् इति अध्याह्रियते, पूर्वस्मात् श्लोकात् अयं सन्दर्भः अत्र आगच्छति। भरतः रामं ययाचे। कीदृशः रामः? प्रथमे वाक्ये विद्यमानाः अन्ये सर्वेपि शब्दाः रामस्य विषये वदन्ति। कीदृशः रामः? अशक्यम् अपाक्रष्टुं निर्देशात् स्वर्गिणः पितुः। अन्वयं कुर्मश्चेत् स्वर्गिणः पितुः निर्देशात् अपाक्रष्टुम् अशक्यः रामः। पिता मरणात् पूर्वं किञ्चित् वचनम् उक्तवान्, तादृशस्य वचनस्य त्यागं कर्तुं यः रामः इदानीं सज्जः नास्ति तादृशः अयं रामः इति अत्र आशयः। स्वर्गिणः प्रत्येकं शब्दं पश्यामः। स्वर्गिणः। स्वर्गः अस्य अस्ति इति स्वर्गिन्, दण्डः अस्य अस्ति इति दण्डिन्, तथैव स्वर्गः अस्य अस्ति इति स्वर्गिन्। स्वर्गः अस्य अस्ति इत्युक्ते स्वर्गः भोग्यत्वेन अस्य अस्ति। दशरथः स्वर्गं गत्वा तत्र स्वर्गसुखं भुङ्क्ते इति आशयः। स्वर्गः भोग्यत्वेन अस्य अस्ति इति स्वर्गिन्। तत्र प्रथमैकवचनं स्वर्गी, षष्ठ्यैकवचनं स्वर्गिणः। स्वर्गिणः पितुः निर्देशात्। निर्देशः इत्युक्ते आदेशः, आज्ञा, वचनम्, अनुशासनं, निर्णयः। तादृशः मरणात् पूर्वं दशरथेन
यः आदेशः दत्तः तस्मात् आदेशात् अपाक्रष्टुम्, आक्रष्टुम् is to attract, अपाक्रष्टुम् is to pull back, अपाक्रष्टुम् दूरीकर्तुं निवर्तयितुम् इति अर्थः। अशक्यः, न शक्यः इति अशक्यः कर्मणि प्रयोगः अस्ति। कर्तरि प्रयोगः कथं? भरतः रामम् अपाक्रष्टुं न शक्नोति इति कर्तरि प्रयोगः, भरतेन रामः अपाक्रष्टुं न शक्यः इति कर्मणि प्रयोगः। इत्युक्ते पिता स्वर्गगमनात् पूर्वं यम् आदेशम् अददात् तस्य आदेशस्य पालनस्य कार्यम् इदानीं रामः कुर्वन् अस्ति। तस्मात् कार्यात् यं दूरीकर्तुं न शक्यं तादृशः रामः तं रामं भरतः अयाचत। भरतः तं रामं पृष्टवान्। किं पृष्टवान्? किं ययाचे? पादुके। ययाचे पादुके, पादुकाद्वयं पृष्टवान् इति आशयः। पादुका इति आकारान्तं प्रातिपदिकम् उपानत्, पादु पाद आच्छादनम् इति पर्यायशब्दाः। कदा भरतः एतादृशं पादुके ययाचे? पश्चात्, अनन्तरम् इति अर्थः। कस्य अनन्तरं? यदा रामेण स्वस्य अन्तिमः निर्णयः उक्तः, अहं नैव प्रत्यागमिष्यामि इति अन्तिमं निर्णयं यदा रामः उक्तवान्, तदा गमनात् इत्युक्ते प्रत्यागमनात् पूर्वं भरतः रामं पादुके ययाचे। किमर्थं ययाचे? वेरी ब्यूटिफुल वर्ड, राज्याधिदेवते कर्तुम्। तत् पादुकाद्वयम् एव राज्यस्य मुख्या देवता भवेत्। भरतः स्वयं तत्र राजा इति नाम्ना राज्यं न करिष्यति, अपि तु पादुकाद्वयं राज्यस्य मुख्या देवता भवेत् इति हेतुना सः रामं पादुके ययाचे। कर्तुम् इत्युक्ते क्रू धातोः तुमुन् प्रत्ययान्त रूपं, राज्याधिदेवता इत्युक्ते राज्यस्य अधिदेवता, राज्यस्य स्वामी, राज्यस्य शासकः। अधिदेवता इत्युक्ते अधिष्ठात्री, मुख्या देवता, अध्यक्षा, प्रमुखा देवता, सा अधिदेवता। देवपूजकः ब्राह्मणः इत्यत्र यथा उत्तरपदलोपः अस्ति, तथैव अधिष्ठात्री देवता अधिदेवता इत्यत्रापि उत्तरपदलोपी तत्पुरुषसमासः वर्तते। एतादृशम् अहं राजा न भविष्यामि, अहं ज्येष्ठस्य पादुकाद्वयम् एव शासकरूपेण स्थापयिष्यामि इति चिन्तयित्वा तादृशं कर्तुं भरतः तम् इत्युक्ते ज्येष्ठम् इत्युक्ते रामं पादुकाद्वयम् अयाचत। स्वर्गिणः पितुः निर्देशात् अपाक्रष्टुम् अशक्यं तं पश्चात् राज्याधिदेवते कर्तुं पादुके ययाचे। सरलः एव श्लोकः। दिवंगत पितुः आदेशात् यं रामं दूरीकर्तुं न शक्यमासीत् तं रामं भरतः तस्य उपानहौ, उपानत् उपानहौ उपानहः उपानहौ शासकरूपेण स्थापयितुम् अयाचत्। पितुः निर्देशे वर्तमानं रामम् आनेतुम् अक्षमः भरतः राज्यपालनाय तत् पादुके याचितवान् इति पुस्तके दत्तः अर्थः। रघुवंशस्य 12 सर्गस्य 18 श्लोकः। सविसृष्टस्तथेत्युक्त्वा भ्रात्रा नैवाविशत् पुरीम् नन्दिग्रामगतस्तस्य राज्यं न्यासमिवाभुनक्। वाक्यद्वयमस्ति अत्र, सरलः एव श्लोकः। इदानीं भरतः पादुकाद्वयं स्वीकृत्य पुनरागतवान्, परन्तु सः अयोध्यां नैव प्राविशत्, अपि तु नन्दिग्रामः इत्याख्ये ग्रामे एव सः प्राविशत्। तत्र स्थित्वा एव पादुकयोः आधारेण सः राज्यम् अचालयत् इति अत्र आशयः। पदच्छेदं पश्यामः। सः विसृष्टः तथा इति उक्त्वा भ्रात्रा न एव अविशत् पुरीम्
नन्दिग्रामगतः तस्य राज्यं न्यासम् इव अभुनक् इति पदच्छेदः। अत्र प्रथमायां पङ्क्तौ एकं वाक्यं, द्वितीयायां पङ्क्तौ अपरं वाक्यं। पश्यामः क्रमेण। प्रथमा पङ्क्तिः नैव अविशत्, सः नैव अविशत्, सः प्रवेशं नैव कृतवान्। अविशत् इति विश प्रवेशने इत्यस्य धातोः लङ्लकारस्य रूपं, प्रवेशं कृतवान् इति आशयः। नैव अविशत्, प्रवेशं नैव कृतवान्। कुत्र नैव अविशत्? पुरीं नैव अविशत्। प्रथमायाः पङ्क्तेः अन्तिमः शब्दः पुरीम् इत्युक्ते नगरीम्, अयोध्यानगरीं भरतः नैव प्रत्यागच्छत् इति आशयः। कीदृशः भरतः? भरतस्य विशेषणं विसृष्टः। विसृष्टः इत्युक्ते सेण्ट् बैक्, परावर्तितः, प्रतिप्रेषितः। इदानीम् अहं न आगच्छामि, त्वमेव गच्छ इति उक्त्वा यः पुनः प्रेषितः अस्ति तादृशः भरतः। दिस् वर्ड इज वेरी ब्यूटिफुल। विसृष्ट, अत्र वि उपसर्गपूर्वकः सृज धातुः तस्य क्त प्रत्ययन्तरूपमस्ति। विसर्जनं कृतम् इति अर्थः। Typically in these days the word visarjana is somehow related to immersion in water, परन्तु तादृशः संस्कृते अर्थः नास्ति। विसर्जनम् इत्यस्य अर्थः अस्ति मूलस्थाने प्रेषणं कृतम्। So for example, in the Ganesha festival or in the Durga festival, the Visarjana done of that idol is basically sending that idol back to the original place from where it came. So मूल स्थाने प्रेषणं यत् क्रियते तद् विसर्जनम् इति नाम्ना उच्यते। तादृशमेव भरतः अयोध्यातः आगतः, तस्य अयोध्यां प्रति कृतं प्रेषणम्, अतः एतादृशः भरतः विसृष्टः इति उक्तः अस्ति। स्वस्य पादुके दत्वा यं रामः पुनः अयोध्यां प्रति प्रेषितवान् तादृशः भरतः। विसृष्टः इति कर्मणि प्रयोगः। कः विसृष्टः? भरतः इति कर्म। केन विसृष्टः? भ्रात्रा इति कर्ता। रामेण ज्येष्ठेन विसृष्टः। कदा विसृष्टः? The remaining part of the first line, तथा इति उक्त्वा। तथा अस्तु इत्युक्ते त्वं मम पादुकाद्वयम् इच्छसि चेत् एते मम पादुके गृहाण, तथैव भवतु इति उक्त्वा सः विसृष्टः। रामेण त्वं मम पादुके स्वीकृत्य अयोध्यां गच्छ इति उक्त्वा पुनः प्रेषितः भरतः सः नैव पुरीम् अविशत्, सः अयोध्यां नैव प्राविशत्। तर्हि भरतः किम् अकरोत्? तत् द्वितीयायां पङ्क्तौ वर्तते। सः अभुनक्, अन्तिमः शब्दः। सः इति शब्दः पुनः तत्र अन्वेति। किमर्थं? द्वितीयं वाक्यमस्ति। सः अभुनक्। अभुनक् इत्युक्ते पालनं कृतवान्। भुज इति रुधादिगणस्य धातुः अस्ति, तस्य परस्मैपदं लङ्लकारस्य प्रथमपुरुष एकवचनम् अभुनक् इत्युक्ते पालनं कृतवान् इति आशयः। इदानीमत्र कश्चन व्याकरणविशेषः अस्ति। कालिदासेन व्याकरणस्य अत्र कथं स्वस्य श्लोके उपयोगः कृतः अस्ति इति पश्यामः। भुज इति धातोः धातुपाठे त्रयः अर्थाः सन्ति। पालनं टु प्रोटेक्ट, उपभोगः टु एन्जॉय, भोजनं टु ईट। एतेषु पालनम् इत्यस्मिन् अर्थे अयं धातुः परस्मैपदी अस्ति। भोजनं तथा च उपभोगः इत्येतयोः द्वयोः अर्थयोः अयं धातुः आत्मनेपदी अस्ति। यथा राजा प्रजां भुनक्ति, राजा प्रजां पालयति इति अर्थः। परस्मैपदे प्रयोगः अस्ति। राजा पृथिवीं भुङ्क्ते, आत्मनेपदे प्रयोगः अस्ति। राजा
पृथिव्याः उपभोगं स्वीकरोति, एन्जॉयज ऑल द नेचुरल रिसोर्सेस, लग्जरीज, व्हाटएवर इति अर्थः। राजा अपूपान् भुङ्क्ते, खादति इति अर्थः। इदानीम् अभुनक् इति परस्मैपदे प्रयोगः, अतः भरतः अपालयत् इति अर्थः। भरतः रामस्य राज्यम् अपालयत्, अभुनक्। किम् अभुनक्? तत्रैव शब्दः अस्ति, राज्यम् अभुनक्। तस्य इत्युक्ते रामस्य, इदं राज्यं रामस्य अस्ति, मम नास्ति इति चिन्तनेन भरतः एतं राज्यम् अपालयत्। व्याकरणविशेषः कः? अभुनक् इति परस्मैपदे प्रयोगः, अतः भरतः राज्यं केवलम् अपालयत्, तस्य उपभोगं न स्वीकृतवान् इति आशयः। वेरी ट्रिवियल बट वेरी इंपॉर्टेंट थिंग। भुनक्ति वर्सेस भुङ्क्ते, पालयति वर्सेस उपभोगं स्वीकरोति। सः भेदः अत्र कालिदासेन परस्मैपदस्य प्रयोगेण स्पष्टीकृतः अस्ति। अग्रे पश्यामः, अयोध्या राज्यं सः कीदृशम् अपालयत्? नन्दिग्रामगतस्तस्य राज्यं न्यासम् इव अभुनक्। न्यासः इव। न्यास इत्युक्ते a deposit given by somebody. So somebody has kept a deposit with us and it is our responsibility to protect it and return it back to that person when that person comes. That is called न्यास। अनेकाः पर्यायवाचि शब्दाः सन्ति। विक्षेपः, उपनिधिः, स्थाप्य द्रव्यं, चिह्नं, समर्पित वस्तु और simply a deposit। इदं रामस्य एव राज्यमस्ति, सः इदानीं रक्षणार्थं तत् मह्यं दत्तवान्, यावत् सः न प्रत्यागमिष्यति तावत् मया अस्य रक्षणं कृत्वा रामे प्रत्यागते सति तस्मै इदं राज्यं दातव्यम् इति भावनया भरतः तत् राज्यम् अपालयत्। अन्तिमः शब्दः नन्दिग्रामगतः। कीदृशः भरतः? नन्दिग्रामगतः। नन्दी इति तस्य ग्रामस्य नाम। You can see it on the map. It is on the south side of Ayodhya. अयोध्यायाः दक्षिणे भागे स्थितः अयं प्रदेशः। तत्र नन्दिग्रामं गतः, द्वितीया तत्पुरुष समासः अस्ति। नन्दिग्रामं गतः तादृशः भरतः। अतः भरतः अयोध्यां नैव प्राविशत्, अपितु नन्दी इत्याख्ये ग्रामे उषित्वा सः रामस्य राज्यं निक्षेपम् इत्युक्ते डिपोजिट, उपनिधिः इव अपालयत् इति अत्र सामान्यः अर्थः। पश्यामः अन्वयः। तथा इति उक्त्वा भ्रात्रा विसृष्टः सः पुरीं नैव अविशत्, अपितु नन्दिग्रामगतः सन् तस्य राज्यं न्यासम् इव अभुनक्। त्वं मम पादुके स्वीकृत्य गच्छ इति उक्त्वा रामेण पुनः प्रेषितः भरतः अयोध्यां नैव प्राविशत्, अपितु नन्दिग्रामे उषित्वा, वस इत्यस्य क्त्वान्तं, नन्दिग्रामे उषित्वा रामस्य राज्यं निक्षेपम् इव सः पर्यपालयत्। पादुका प्रदानानन्तरं सः भरतः नन्दिग्रामे वसन् रामस्य राज्यं प्रत्यर्पणाय निक्षेपम् इव अपालयत् इति अत्र आशयः। रघुवंशस्य 12 सर्गस्य 19 श्लोकः। दृढभक्तिरिति ज्येष्ठे राज्यतृष्णापराङ्मुखः, मातुः पापस्य भरतः प्रायश्चित्तमिवाकरोत्। पुनरेकवारं सरलः श्लोकः। भरतः तत्र नन्दिग्रामे एव उषित्वा एज इफ मातुः पापस्य प्रायश्चित्तम् इव अकरोत्, स्वयं सः राज्यं न स्व्यकरोत् इति आशयः। दृढभक्तिः इति ज्येष्ठे राज्य
तृष्णापराङ्मुखः एकः शब्दः समस्तपदमस्ति। मातुः पापस्य भरतः प्रायश्चित्तम् इव अकरोत्। पश्यामः। प्रथमं द्वितीयां पङ्क्तिं सम्पूर्णरूपेण स्वीकरोमि। एकं सरलं वाक्यमस्ति, भरतः मातुः पापस्य प्रायश्चित्तम् अकरोत् इव। That iva is to be put at the end. भरतः मातुः पापस्य प्रायश्चित्तम् अकरोत् इव, as if he did the prayashchitta of the papa done by his mother. पश्यामः। रामस्य पादुके स्वीकृत्य रामस्य राज्यं न्यासम् इव पालयन् डिपोजिट नन्दिग्रामे उषित्वा भरतेन कीदृशम् आचरणं कृतं? स्वस्य मात्रा कृतस्य पापस्य प्रायश्चित्तमेव तेन स्वीकृतम् इति मन्यामहे इति दृश्यते। पापम् इत्युक्ते दुष्कृतं निन्द्यं कार्यं, प्रायश्चित्तम् इत्युक्ते शुद्धिः, पापस्य शुद्धिः, प्रायस्य चित्तं यस्मात् तत् प्रायश्चित्तम्। अंडरस्टैंड दिस समास। प्रायः इत्युक्ते पापम्, चित्तम् इत्युक्ते संशोधनं विशोधनं शुद्धिः, पापस्य शुद्धिः, यस्मात् इत्युक्ते यस्मात् कार्यात् पापस्य शुद्धिः भवति तत् कार्यं प्रायश्चित्तम् इति नाम्ना ज्ञायते। तत्र स्मृतिवाक्यमपि प्रसिद्धमस्ति, प्रायः पापं समुद्दिष्टं चित्तं तस्य विशोधनम्। Prayaha has many meanings, Chittam also has many meanings. The meaning that you have to take over here, Prayaha ityukte papam, Chittam ityukte tasya vishodhanam, Papasya vishodhanam, Shuddhihi, Samshodhanam, Yasmat Karyat udbhavati, Tat Karyam, Prayaschittam iti namna jnayate, Praya plus Chitta, Sa comes over there, Vartika is given, Prayaschitta iti tatra Shabdaha siddhyati. Bharataha मातुः पापस्य प्रायश्चित्तं स्वीकरोति चेत् कथं व्यवहारः कुर्यात्? If somebody has told him, do the prayashchitta of the papa done by your mother, or if somebody tells his mother, do the prayashchitta of the papa done by you, how would they behave? Something like that he was behaving iti arthah. तथैव इत्युक्ते मातुः पापस्य प्रायश्चित्तं सः स्वीकुर्यात् चेत् कथं सः व्यवहारं कुर्यात्, टाइपिंग मिस्टेक, कथं व्यवहारं कुर्यात् तादृशं व्यवहारं सः अकार्षीत् इति आशयः. Now this is something important because this particular eva word over here is not used in the normal sense of upama. If you take the first shloka of Raghuvamsha, Vagarthaviva Sampraktau, Tatra Iva iti Shabdaha Upamayaha Nirdesharthamasti. When there is an Upama, you have Upamana, you have Upameya, you have Samanya Dharma, the common quality that has been compared, but it is nothing like that over here. Atra Iva Shabdasya Arthaha Aham Manye iti Drushyate, as if इति अर्थे अयम इव इति शब्दः अत्र प्रयुक्तः अस्ति. This in अलंकार शास्त्र is called उत्प्रेक्षालंकार. Even in the previous shloka that we just now saw, nyasam iva abhunak, so as if it was a deposit. Rama did not give him a deposit, but as if it was a deposit, he protected. Tatrapi उत्प्रेक्षा अलंकारः आसीत्. So manye, नो चेत् इव, नो चेत् इति दृश्यते, एतादृशाः शब्दाः यत्र वाक्ये प्रयुक्ताः सन्ति तत्र उत्प्रेक्षालंकारः भवितुम् अर्हति. So iva can be used either for upamalankara or for utprekshaalankara. You have to look at the context and understand what alankara is there. So this is an example of utprekshaalankara. This is just a side discussion. None of that is required for your exam. अग्रे गच्छामः. कीदृशः भरतः, द्वितीयायाः पङ्क्तेः अर्थः अस्माभिः स्वीकृतः. कीदृशः भरतः इदानीं पश्यामः. दृढभक्तिरिति ज्येष्ठे, so that's one. राज्यतृष्णा पराङ्मुखः, that's second. विशेषणद्वयम् अत्र उक्तमस्ति. कीदृशः भरतः,
ज्येष्ठे दृढभक्तिः भरतः. Those of you who have attended the Bhashapaka 3 classes, this shloka was discussed in Bhashapaka 3 specifically for this word Drudha Bhakti. That was all grammar aspect, not required for you in your exam. But if you're interested, you can visit Bhashapaka 3, one of the classes, and you can see detailed grammar discussion over there. किमर्थं मया इदानीम् एतदुक्तं? दृढभक्तिः इति कीदृशं समस्तपदं, तस्य विग्रहः कथं क्रियते इति चेत् दृढं भक्ति यस्य सः, not दृढा भक्ति यस्य सः. सामान्य रूपेण you would say दृढा भक्तिः यस्य सः, but by doing that some grammatical problem comes. That is already explained in that Bhashapaka class. It's not required over here, but still I'll talk it very briefly. But in order to avoid that problem, दृढं भक्तिः यस्य सः इति विग्रहः स्वीक्रियते. परीक्षायाम् अपि अयमेव विग्रहः तत्र लेखनीयः. Mallinatha also comments on this point. Everybody unanimously gives the vigraha as dhrudham bhaktihi yasya saha. You have to take that vigraha. So कीदृशः भरतः? ज्येष्ठे दृढभक्ति भरतः. ज्येष्ठे इत्युक्ते रामे, दृढभक्तिः इत्युक्ते दृढं भक्तिः यस्य सः. दृढम और दृढ़ा इत्युक्ते तीव्रा, अतिशयिता. I should have written दृढम actually. So दृढम इत्युक्ते तीव्रम, अतिशयितम. भक्तिः इत्युक्ते विश्वासः, अनुरक्तिः, प्रीतिः, सेवा इत्यादयः. यस्य मनसि रामस्य विषये तीव्रा भक्तिः आसीत्, तीव्रः विश्वासः आसीत्, तादृशः भरतः दृढभक्तिः भरतः इति उच्यते. अत्र दृढा भक्तिः यस्य सः इति विग्रहः यदि क्रियते तर्हि तत्र दृढा भक्तिः इति समस्तपदं सिद्ध्यति. There is a sutram in Ashtadhyayi, Striyaha Pumvad Bhashita Pumskad and so on. It's a pretty big sutra. As per the rules of that sutra, Drudha Bhaktihi Yasya Saha becomes Drudha Bhaktihi. Parantu Asmabhihi Kimishyate Drudha Bhaktihi Ishyate. Ataha Atra Drudha iti Shabdasya Napumsake Prayogaha Karniyaha iti Vayyakarnaihi Samadhanam Svikrutam Asti. अपि च कश्चन अन्यः अपि अत्र विशेषः वर्तते. Now you are all familiar with this kind of sentence construction. ज्येष्ठे दृढभक्तिः इति असमर्थसमासः. दृढभक्तिः इति भरतः. दृढं भक्तिः यस्य सः भरतः. So ज्येष्ठे भरतः doesn't make any sense. ज्येष्ठे भक्तिः. So समासस्य केवलम् एकः एव अंशः ज्येष्ठे इत्यनेन सह अन्वेति. ज्येष्ठ इत्यस्य अन्वयः केवलं भक्तिः इत्यनेन सह अस्ति, दृढभक्तिः इत्यनेन सह न. अतः अत्र असमर्थसमासः. ज्येष्ठे दृढभक्ति इत्युक्ते रामस्य विषये यस्य मनसि दृढा भक्तिः आसीत्. Understand this. When you are just creating the statement, you can say dृढा भक्तिः. But when you are giving the vigraha of Drudha Bhaktihi, you should say Drudham Bhaktihi. There is no problem in saying Drudha Bhaktihi as two separate words. Only when it comes to the samasa, if you want to give the vigraha of Drudha Bhaktihi, you cannot say Drudha Bhaktihi Yasya Saha. You have to say Drudham Bhaktihi Yasya Saha because of some grammatical rules. परंतु दृढ़ा भक्तिः इति वाक्य प्रयोगः दोषाय नास्ति. अतः दृढ़ा ज्येष्ठे भक्तिः तादृशः भरतः अत्र मातुः पापस्य प्रायश्चित्तम् अकरोत् इव इति आशयः. इतोपि एकः व्याकरणविशेषः अत्र वर्तते. ज्येष्ठे भक्तिः. ज्येष्ठे इति सप्तम्याः प्रयोगः. This is a very special saptami. We call it Vaishayikam Adhikaranam. So Jyeshthe Bhaktihi is not like Kate Devadattaha. When you say Kate Devadattaha or when you say Jale Meenaha, it's a physical object inside or attached to another physical object. Parantu atra tadrisham nasti. Jyeshthe Bhaktihi ityukte Jyeshthasya Vishaye Bhaktihi.
अतः अत्र वैषयिकं विषयः इति तत्र अध्याहारः क्रियते, अतः वैषयिकम् अधिकरणम्, अधिकरणम् इत्युक्ते अधिकरणकारकं, वैषयिकम् अधिकरणम् अस्ति इति उच्यते, रामस्य विषये भक्ति इति आशयः। सो दैट्स ऑल अबाउट ज्येष्ठे दृढभक्तिः। एतत् भरतस्य विषये प्रथमं विशेषणम्। भरतस्यैव विषये द्वितीयं विशेषणं। पुनः कीदृशः भरतः? राज्यतृष्णा पराङ्मुखः। पराङ्मुख word we have already seen in one of the previous classes. श्रियोप्यासीत् पराङ्मुखः, सः एव अत्र अर्थः। राज्यतृष्णा इत्युक्ते राज्यस्य विषये तृष्णा और राज्यस्य तृष्णा। राज्यम् इत्युक्ते राजलक्ष्मीः, तृष्णा इत्युक्ते अभिलाषा, मोहः, इच्छा, स्पृहा एंड सो ऑन। राज्यतृष्णायाः पराङ्मुखः, राज्यतृष्णा पराङ्मुखः पंचमी तत्पुरुष समासः। पराङ्मुखः सः एव अर्थः, दूरे गतः, विमुखः। अतः राज्यविषयकस्य मोहात् यः दूरे गतः इत्युक्ते राज्यस्य विषये यस्य मनसि किंचिदपि मोहः नासीत् तादृशः भरतः। And there is a very interesting word over here, iti. So the two visheshanas are connected with each other. It's not drudha bhaktihi comma rajya trishna parangmukha. Drudha bhaktihi iti karanat rajya trishna parangmukha. Ityukte drudha bhaktihi asit atah saha rajya parangmukha asit iti ashayah. Technically it doesn't fit. Drudha bhaktihi iti means bharatah iti. But that iti has to be connected with bhakti and not with drudha bhakti. Again, that's doable because this is asamartha samasa. So bharatah kimartham rajya trishna parangmukhah asit ज्येष्ठे दृढ़भक्तिः भरतः अतः सः राज्य तृष्णा पराङ्मुखः। भरतस्य हृदि रामस्य विषये तीव्रा भक्तिः आसीत्, अतएव तस्य मनसि राज्यस्य मोहः नैव अविद्यत, अतएव सः राज्यतृष्णा पराङ्मुखः आसीत् इति आशयः। अन्वयः ज्येष्ठे दृढ़भक्तिः इति राज्यतृष्णा पराङ्मुखः भरतः मातुः पापस्य प्रायश्चित्तम् इव अकरोत्। रामे यस्य तीव्रा भक्तिः आसीत्, अतश्च यस्य मनसि राज्यस्य विषये किंचिदपि लोभः न अवर्तत तादृशः भरतः नंदिग्रामे वसन् राज्यं च पालयन् मन्ये as if स्वस्य मातुः प्रायश्चित्तं स्व्यकरोत्. You don't need to write iva if you are writing manye. I'll fix that word. Either you say swasya matuhu prayashchittam akarot iva, or you say manye swasya matuhu prayashchittam akarot. Both of the words will convey the utpreksha. ज्येष्ठ भ्रातरी श्रीरामे दृढ़भक्तिः भरतः राज्यलोभं विहाय मात्रा कैकेय्या कृतस्य पापस्य स्वयं प्रायश्चित्तं कुर्वन् इव नंदिग्रामे वसन् निर्मल भावेन राज्यं कुर्वन् कालं निनाय इति पुस्तके दत्तः अर्थः। महोदय अत्र दृढभक्तिः why is that असमर्थ? दृढ़ं भक्तिः यस्य सः दृढ़ भक्ति is Bharata. So dृढ़ भक्ति is not दृढ़ा भक्ति, it's not तत्पुरुष समास. It is Bharata, it is anya padartha pradhana. Yeah, okay. So how will you say Jyeshthe Bharat? Jyeshthe Bharat doesn't make sense. Jyeshthe Bhakti. So okay. So Rame Bharatasya Dridha Bhaktihi, or if you are No. Dhrudha Bhaktihi Bharataha. Dhrudha Bhakti iti Bharatasya Visheshanam. Bhaktyaha Visheshanam na. Bharatasya Visheshanam. तर्हि दृढभक्तिः इत्यस्य प्रातिपदिकं दृढभक्ति इकारान्त पुल्लिङ्गपदम्। इकारान्त पुल्लिङ्गः शब्दः दृढभक्ति। रघुवंशस्य 12 सर्गस्य 20 श्लोकः। रामोऽपि सह वैदेह्या वने वन्येन वर्तयन्
चचार सानुजः शान्तो वृद्धेक्ष्वाकुव्रतं युवा. So this is like a concluding shloka of one section. इदानीं भरतः निर्गतः, रामः अपि तत्र वने जीवनं यापयामास, किञ्चित् कालं यापयामास इति अत्र conclusion अस्ति. किमर्थमिति चेत् from the next shloka onwards a different story starts. अतः अत्र भरतः प्रत्यागतः तस्य conclusion अत्र दत्तमस्ति. रामः अपि सह वैदेह्या वने वन्येन वर्तयन् चचार सानुजः शान्तः वृद्ध इक्ष्वाकुव्रतं युवा. पश्यामः अत्र क्रियापदं चचार, कर्ता रामः, रामः चचार, चर गतौ भक्षणे इति धातुः, तस्य लिट् लकारस्य प्रथमपुरुष एकवचनम्, आचरणं कृतवान्, पालनं कृतवान्, अपालयत् इति अर्थः. कया सह, वैदेह्या सह. So both of them, Lakshmana's nirdesh is also there, Sanujaha, that's right on the next bullet. Kidrishaha Ramaha, Sanujaha. In the same way, Kaya saha chachara, Vaidehya saha, Vaidehi ityukte Sita, Videhasya apatyam Stri iti Vaidehi, Vaidehya saha, Kimcha, Punaha Kidrishaha Rama, Lakshmanena saha, Sanujaha. So both references are there. Lakshmanena saha vidyamanaha Ramaha, Anujena saha vidyamanaha iti saha purvapada bahuvihi, Anujayate iti Anujaha, Lakshmanaha iti ashayaha. Ataha Ramaha api. Api is used to connect to the previous shloka. Yatha Bharataha tatra gatva karyam prarabdhavan, तथैव अत्र अपि रामः वने जीवनं प्रारभत इति आशयः. सीतया सह अपि च लक्ष्मणेन सह. पुनः कीदृशः रामः? अत्र शब्दः अस्ति शान्तः. Even after all this turbulence, he was completely balanced. षड्रिपुभिः जातः उद्वेगः यस्य मनसि नैव अवर्तत तादृशः जितेन्द्रियः शमनं प्राप्तः रामः. अतः शान्तः इति निर्देशः कृतः अस्ति. पुनरेकवारं कीदृशः रामः? युवा रामः, तरुणः रामः. He had just got married and immediately he was sent to the exile. So युवन् इति नकारान्तं प्रातिपदिकं, तस्य प्रथमैकवचनं युवा. तरुणः बाल्यकालाद् बहिः आगतः. The next stage after the बाल्यकाल is तारुण्य. विवाहे जातेः सह वनं गतः, अतः तरुणः एव आसीत् इति आशयः. एतादृशः शान्तः युवा सानुजः रामः वैदेह्या सह किं चचार? वृद्धेक्ष्वाकुव्रतं चचार. वृद्ध इत्युक्ते जीर्णः, ओल्ड, येषाम् अधिकं वयः अभवत् ते. इक्ष्वाकु means इक्ष्वाकु वंशस्य राजानः. The kings of Ikshvaku dynasty. Rama was from the Ikshvaku Vamsha. So the kings of Ikshvaku dynasty, when they became old, they used to go for Vanaprastha and they used to spend the remaining life as a sadhu, as a sannyasi, by consuming whatever is available in the Vana, by getting rid of all the luxury and so on. तादृशं जीवनम् इदानीं रामः युवा सन् एव यापयामास. अतः इक्ष्वाकुवंशस्य वृद्धाः राजानः पुत्रादिकानाम् अभिषेकादनन्तरं वानप्रस्थाश्रमं स्वीकृत्य यादृशं जीवनं, यादृशानि व्रतानि कुर्वन्ति स्म, तादृशं जीवनं रामः तरुणः सन् एव आचरत्. तादृशं तपोवनवासरूपं जीवनं सः आचरत् इति आशयः. Now here is a very important grammatical aspect that you all should know. This is not taught typically in any classes.
And this is definitely not required for your Chittur exam, but still understand this. Give me 1 minute. So here I have presented the Shabda Patha from ashtadhyayi.com. All the Shabdas are listed in sequence, and as you can see, there are Akaranta Shabdas in the beginning, and somewhere over here around 61, 62, 63 and so on, you will see a special set of Shabdas listed: Panchala, Yaska, Kharapayana, Basteya, Maitreya, Gargya and so on. What is so special about these Shabdas, you may ask? And here is the answer. Look at how their vibhakti forms are. Panchalaha, Panchalau, Panchalaha, not Panchalaha, Panchalaha. So this Panchala word is generated from an original word called Panchala. Panchala ityasmat shabdat anapratyay krute Panchalaha iti siddhyati. That ana pratyay is somehow removed and the original word panchala gets the bahuvachana pratyaya. It's same everywhere. Panchalam, panchalau, and not panchalan but panchalan. You can see the same thing in the next word also. Yaskaha, yaskau, yaskaha, not yaskaha. Yaskam, yaskau, yaskan. Sometimes the difference is very clear and explicit. Kharapayanaha, kharapayanau, kharapaha. So that ayana, which was a tadhita pratyay, goes away, and kharapaha. Atreya, it is generated from atri. Atreyaha, atreyau, atrayaha. Anena prakarena eteshu shabdeshu bahuvachanasya रूपे तद्धित प्रत्ययस्य लोपः भवति. अतः बहुवचनस्य रूपं मूल शब्द सदृशम् अस्ति, न हि तद्धित प्रत्ययान्त सदृशम्. Now with this background, understand this point. इक्ष्वाकुः इति कस्यचन जनपदस्य नाम अस्ति. अस्मात् इक्ष्वाकु इति शब्दात् अण प्रत्ययः क्रियते चेत् ऐक्ष्वाक इति तत्र विद्यमानः राजा. So Ikshvaku is the name of the family or the name of the Janapada, both. Tatra Vidyamanaha Raja Aikshvaka, and this Aikshvaka word is that special category. They are called Tadraja Samyaka words in Vyakarana. So this is one of those special words. Ataha tasya rupani katham bhavanti? Aikshvakaha, Aikshvakau, and in the Bahuvachana, that Ana will go away. इक्ष्वाकु शब्दस्य बहुवचनं तत्र स्वीक्रियते इक्ष्वाकवः. बहुवचनस्य प्रक्रियायाम् अण प्रत्ययस्य लोपः भवति. इक्ष्वाकु प्लस अण प्लस जस, that अण is removed. इक्ष्वाकु प्लस जस इक्ष्वाकवः. एते वृद्धाः इक्ष्वाकवः तेषां व्रतम्. So that's how that entire thing has to be broken apart. वृद्धिक्ष्वाकु व्रतम् इत्युक्ते वृद्धाः इक्ष्वाकवः ते वृद्धेक्ष्वाकवः. एकः अस्ति चेत् वृद्धः ऐक्ष्वाकः, द्वौ स्तः चेत् वृद्धौ ऐक्ष्वाकौ, अनेके सन्ति चेत् वृद्धाः इक्ष्वाकवः. That's why he says वृद्ध इक्ष्वाकवः गुणं कृत्वा वृद्धेक्ष्वाकवः तेषां व्रतम्. So Vruddha plus Ikshvaku plus Ana plus Jasa, that Ana goes away. Vruddha plus Ikshvaku plus Jasa, Tesham Vratam, Vruddhe Kshvaku Vratam. Tasya Vigraha Katham Bhavati? Vruddhe Kshvakunam Vratam. Ikshvaku Vamshasya Vruddhaha Rajanaha Yadrisham Vanam Gatva Vratam Kurvanti Sma Tadrisham Vratam Atra Ramena Tarunye Eva Krutam iti आशयः. One last component is remaining, very simple. Kim kurvan saha etadrisham vratam vruddhekshvaku vratam acharat vane vanyena vartayan. Anuprasaha vartate. Vane, vanam ityukte aranyam, kananam, vipinam. Vane वन्येन, वन्य इत्युक्ते वने विद्यमानानि कंदमूलादीनि. So he did not have any luxury over there. वने विद्यमानानि कंदमूलानि खादित्वा
सः तादृशं व्रतम् आचरत्. सो वने वन्येन वर्तयन्, वर्तयन् इत्युक्ते वृत्तिं सम्पादयन्, वर्तनं कृत्वा. सो वने कन्दमूलादीनां भक्षणं कृत्वा इत्युक्ते यथा वनवासिनः निवसन्ति तथैव आचरणं कृत्वा रामः वानप्रस्थाश्रमसदृशं जीवनं यापयामास इति आशयः. सानुजः शान्तः रामः अपि वैदेह्या सह वने वन्येन वर्तयन् वृद्धेक्ष्वाकुव्रतं युवा एव सन् चचार. भरतस्य निर्गमनाद् अनन्तरं शान्तः रामः सीतया लक्ष्मणेन च सह वने कन्दमूलादीनि भक्षयित्वा इक्ष्वाकुवंशस्य राजानः वृद्धकाले यथा जीवनं यापयन्ति स्म तथा तारुण्ये एव यापयामास. Look at the wording in the book. यौवने विषयैकदशायामेव. विषयैकदशा, यौवन is the period when the vishaya sukha is full of your senses. तस्याम् अपि अवस्थायां रामः लक्ष्मणेन सीतया च सह वन्यैः कन्दमूलादिभिः जीविकां गमयन् इक्ष्वाकुवंशसञ्जातैः वार्धक्ये अनुष्ठीयमानां मुनिवृत्तिम् आचरत्. इत्युक्ते इक्ष्वाकुवंशे सञ्जाताः राजानः वार्धके यादृशीं मुनिवृत्तिम् आचरन्ति स्म तादृशीं मुनिवृत्तिं सः विषयैकदशायामेव यौवने आचरत् इति आशयः. कन्दमूलादीनि कन्दमूलादीनि इत्युक्ते रूट्स् एंड वेजिटेबल्स. मूल is root, kandamoola. Moola is root, kanda is what do you call like potato and all that. The fruit that gets attached to the root is called kanda. So kandamuladi. Kandamuladi doesn't mean not fruits. It's just a representative word of that class, biting vegetables and fruits and roots. Samapayamah. Agrime saptahe starting from 21 we will continue. वागर्थाविव सम्पृक्तो वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ.